नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे पञ्चविंशः पाठः। एप्रिल् मासस्य 13 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। धात्वर्थप्रकरणे षोडशी सप्तदशी च कारिका अधीता। सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकार निष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम् इति कारिकाद्वयेन अत्र उक्तानाम् अष्टानां पदार्थानां सूत्रप्रामाण्येन क्रियया एव अन्वयः भवति इति प्रतिपादितम्। सम्बोधनान्तशब्दाः कृत्वोऽर्थाः प्रत्ययाः कृत्वसुच् सुच् धा इत्येते त्रयः कारकाणि प्रथमः वतिप्रत्ययः तेन तुल्यं क्रिया चेद्वतिः इति विहितः। धातुसम्बन्धाधिकारनिष्पन्नं धातुसम्बन्धे प्रत्ययाः इत्यनेन विहिताः प्रत्ययाः असमस्तनञ् प्रसज्यप्रतिषेधीयः समास अयोग्यः नञ् यस्य च भावेन भावलक्षणं षष्ठीचानादरे इति सूत्रद्वयेन भावलक्षणे विहिता सप्तमी इत्येते अष्टौ क्रियया एव अन्वयं प्राप्नुवन्ति। तत्र सूत्रप्रामाण्यं प्रदर्शितं कौण्डभट्टेन। किञ्च क्रिया शब्दः अत्र भावनार्थकः न तु फलार्थकः। यद्यपि क्रियते इति क्रिया इति निष्पत्त्या फलवाचकत्वमपि सम्भवति क्रिया शब्दस्य, तथापि योगाद्रूढिर्बलीयसी इत्युक्तत्वात् रूढार्थस्य भावनायाः एव ग्रहणं उचितम् इति युक्तम् इति प्रतिपादितम्। गुणानां परार्थत्वन्यायात् न हि भिक्षुकः भिक्षुकान्तरं याचते सत्यन्यस्मिन् अभिक्षुके इति न्यायेन च सर्वेषामेतेषां भावनायामेव अन्वयः। भावना एव यथा राजानमेव सर्वे सेवकाः सेवन्ते न तु परस्परं, तथा सर्वे एते पदार्थाः भावनायामेव अन्वयं प्राप्नुवन्ति न तु परस्परम् इति। तत्र नैयायिकैः क्वचित् मतभेदः प्रदर्श्यते। यदि पक्षेऽपि वत्यर्थः कारकञ्च नन्यादिषु अन्वेति। वत् इति अत्र प्रयुज्यते पर्वतो वह्निमान् धूमात् महानसवत् इति। तत्र वतिप्रत्ययार्थस्य सादृश्यस्य साक्षात् पक्षे नाम पर्वते अन्वयम् अङ्गीकुर्वन्ति क्रियां विना। कारकञ्च नन्यादिषु एवं भूतले घटः न इत्यादिषु क्रियां विना कारकाणां परस्परान्वयम् अथवा नयर्थस्य कारकेण अन्वयं वा अङ्गीकुर्वन्ति। एवं चेत् चतुर्थ्याः स्पृहिकल्पना त्यज्यताम्। चतुर्थी विभक्तेः विषये तु पुष्पेभ्यः इति प्रयुक्ते स्पृहेरीप्सितः इति अनुशासनबलात् स्पृहयति इति धातुरेव अध्याहर्तव्यः इत्यपि ते अनुरुन्धन्ति। एवं कदाचित् पाणिनिसूत्राणि प्रमाणत्वेन मन्यन्ते, कदाचित् न स्वीक्रियन्ते इति अर्धजरतीयन्यायः न युक्तः। सर्वत्र यदि अनुशासनानुरोधतौल्यं तर्हि सर्वत्र प्रामाण्यम् अङ्गीकर्तव्यं, नो चेत् कुत्रापि मास्तु इत्येवं कौण्डभट्टः अवादीत्। अग्रे एवं कर्त्रादौ विहितानाम् इन्यादीनां क्रियया एव अन्वयः इत्याह। तत्र नवदशकारिकायाः इदम् अवतरणं कृतपूर्वी कटम् इति प्रयोगः अस्ति। कः अर्थः? यः पूर्वं कटं कृतवान् अस्ति। So he who has earlier created or made a kata. इत्यर्थे कृतपूर्वी कटम् इति प्रयोगः। कृतपूर्वी इति शब्दः कथं सिद्ध्यति? पूर्वादिनिः इति सूत्रमस्ति, ततः सपूर्वाच्च इति। पूर्वात् इति अनुवर्तते, सपूर्वात् पूर्वशब्दात्, अर्थात् यत्र पूर्वपदमस्ति
पूर्व इति शब्दात् किञ्चित् पूर्वपदं यथा कृत तत्र इनि इति प्रत्ययः विधीयते कर्त्रर्थे सो पूर्वं कृतम् अनेन सो येन कर्त्रा पूर्वं किञ्चित् कृतं सः कर्ता कृतपूर्वी इत्युच्यते अत्र इनि प्रत्ययार्थः कर्ता कर्त्रादौ विहितानाम् इन्यादीनां क्रियया एव अन्वयः तस्य कर्तुः कुत्र अन्वयः कृत इति कृ धात्वर्थः उच्यते तत्र तद्धात्वर्थक्रियायामेव अन्वयः अत्र कश्चित् प्रश्नः कृतप्रत्ययान्तेन कृतशब्देन वाच्या भावना गुणीभूता सो कृतपूर्वी कः कश्चित् देवदत्तः अतः कृतपूर्वी इत्यत्र कस्य प्राधान्यम् इति चेत् कर्तुरेव प्राधान्यं कर्तरि प्रत्ययः विहितः प्रत्ययार्थः कर्ता एव प्रधानं कृत इति तु गौणम् अप्रधानम् इदानीम् अत्र किं क्रियते कृतपूर्वी कटं कटं पूर्वं कृतवान् इत्यर्थे कटम् इति कर्म उपयुज्यते कर्मणः कुत्र अन्वयः कृत इत्यत्र कृ धात्वर्थे अन्वयः वक्तव्यः यदि क्रियायामेव अन्वयः इत्यङ्गीक्रियते तर्हि कर्मणः कटस्य कृत इत्यत्र यः कृ धातुः तद्धात्वर्थक्रियायाम् अन्वयः वक्तव्यः किन्तु सः प्रधानः न अपि तु गौणः गौण्यां भावनायां कथम् अन्वयः इति प्रश्नः तत्र उच्यते अविग्रहा गतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता इति कारिका अविग्रहा गतादिस्था क्रिया यथा ग्रामादिकर्मभिः सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता इति उदाहरणं प्रदर्शयति कोऽर्थः न विविच्य ग्रहः नाम ग्रहणं यस्याः सा अविग्रहा यस्याः विविच्य ग्रहणं न भवति अर्थात् प्राधान्येन ग्रहणं न भवति गुणीभूता इति यावत् अविग्रहा क्रिया नाम गुणीभूता क्रिया कुत्र गतादिस्था गतादिशब्देषु गुणीभूता क्रिया अविग्रहा गतादिस्था यथा ग्रामादिकर्मभिः यथा च ग्रामङ्गतः इत्यत्र क्तप्रत्ययार्थ गुणीभूतापि क्रिया ग्रामादिकर्मभिः सम्बध्यते ग्रामङ्गतः इति प्रयोगः तत्र क्तप्रत्ययः अस्ति कस्मिन् अर्थे क्तप्रत्ययः ग्रामङ्गतः इत्यत्र कस्मिन् अर्थे क्तप्रत्ययः Anybody? भूतार्थे सत्यं भूतकालार्थकः अस्ति तेन सह कः अर्थः सामान्यतः यदा ग्रामः गतः अथवा पाठः पठितः फलं भुक्तम् इत्यादि उच्यते तत्र कर्मणि क्तप्रत्ययः क्तक्तवतु निष्ठा इत्युच्यते तत्र कर्तर्थे क्तवतु प्रत्ययः कर्मार्थे क्तप्रत्ययः इति सामान्य नियमः अतः गतवान् इत्युक्ते रामः गतवान् बालः गतवान् गतः इत्युक्ते ग्रामः गतः शाला गता मन्दिरं गतम् इत्येवं कर्मणि क्तप्रत्ययः विधीयते अत्र तु कर्तर्थे क्तप्रत्ययः केभ्यश्चित् धातुभ्यः कर्तर्थे क्तप्रत्ययः उक्तः अत्र गतः इत्यस्य गतवान् इत्येव अर्थः ग्रामं गतः इत्युक्ते ग्रामं गतवान् इत्येव अर्थः भूते कर्तरि क्तप्रत्ययः गत्यर्थाकर्मक श्लिशशीन् इत्यादि अस्ति अतः गत्यर्थकानां धातूनां कर्तर्थे क्तप्रत्ययः विधीयते अतः गतः इत्यस्ति तत्र क्तप्रत्ययार्थः कर्ता कर्तुरेव प्राधान्यं क्तप्रत्ययार्थ गुणीभूता क्रिया क्रिया तु अप्रधानं यतः कर्ता प्रधानम् अतः भावना अप्रधाना ग्रामं गतः इति ग्रामम् इति कर्मणस्तु कुत्र अन्वयः गतः इत्यत्र क्रियायामेव अन्वयः
यद्यपि प्रत्ययार्थः कर्ता प्रधानं भावना च गौणी तथापि कर्मणः ग्रामस्य अप्रधानभावनया एव अन्वयः भवति। एवमेव यथा च ग्रामङ्गतः इत्यत्र क्तप्रत्ययार्थगुणीभूतापि क्रिया ग्रामादिकर्मभिः सम्बध्यते तथा कृतपूर्वीकटम् इत्यत्रापि गुणभूता इन्यादिभिः अत्रापि गुणभूता क्रिया इन्यादिभिः इनि प्रत्ययार्थः कर्ता कटम् इत्यत्र कर्म एतैः अन्वेति अर्थात् कर्तुः कर्मणश्च अत्रापि क्रियया एव अन्वयः क्रिया प्रधाना एव भवेत् इति नास्ति नैर्भर्यं गौणक्रियायामपि अन्वयः भवितुम् अर्हति इति उच्यते। न च वृत्तिमात्रे समुदायशक्तेः वक्ष्यमाणत्वात् तत्र अन्तर्गता भावना पदार्थैकदेशः इति कथं तत्र अन्वयः इति वाच्यम्। सो बट दिस ब्रिंग्स अस टू अ प्रॉब्लम। सर्वत्र वृत्तिमात्रे समुदायशक्तिः एतत्तु वैयाकरणानां सिद्धान्तः। सर्वासु वृत्तिषु अत्र वृत्तिपदेन पञ्चवृत्तयः नाम कृत् तद्धित समास एकशेष सनाद्यन्त धातुवृत्तयः इति पञ्चवृत्तयः। ओके, सो वृत्ति शब्दः बहुषु अर्थेषु प्रयुज्यते। इट्स अ वेरी वेरी वाइडली यूज्ड टर्म। यथा पदपदार्थ संबंधः वृत्तिः इत्युच्यते तदा शक्तिः लक्षणा व्यञ्जना इति वृत्तिपदार्थः। एवमेव वृत्तिः वर्तते इति वृत्तिः वर्तनक्रियायाम् अस्ति। वृत्तिः प्रवृत्तिः इत्यर्थेपि वृत्तिः उद्योगः इत्यर्थे अस्ति। अत्र तु कृत् तद्धित समास एकशेष सनाद्यन्त धातुवृत्तयः इत्युच्यते। तत्र परार्थाभिधायिका वृत्तिः परार्थाभिधानं वृत्तिः। So vritti is a grammatical process in which words come together to indicate something else. यथा कृत पच धातुः नुल् प्रत्ययः तेन पाककर्ता उच्यते। एवं राजः राज्ञः पुरुषः इति समासे राजपुरुषः इति पृथक् अर्थः प्रतीयते। इत्येवं सर्वासु वृत्तिषु वृत्तिमात्रे नाम सर्वासु वृत्तिषु समुदायशक्तेः वक्ष्यमाणत्वात् सर्वत्र तत्र समुदायस्यैव प्राधान्यम्। So the component meanings are considered gauna and the samudaya shakti is considered pradhana. Tatra antargata bhavana padartha ekadeshah. So a bhavana which is part of the vritti is not a separate padartha, it is a part of a padartha. Padartha ekadeshah. Ekadeshah nama bhagah athava avayavah. So it is not a padartha, complete padartha by itself, it is only a part of a padartha. So the whole word conveys some padartha. Tatra kaschid bhagah bhavanayaha. Vrittau ekadeshanvayah nangikhriyate and we do not accept ekadeshanvaya in vritti. Say for example, rajnyah purushah ityasti, rajapurushah iti samasah bhavati. Kintu यदि ऋद्धस्य राज्ञः पुरुषः इत्युच्यते, ऋद्धः नाम धनी श्रीमान् इत्यर्थः, तादृशस्य राज्ञः पुरुषः इति यदि अस्ति तर्हि तत्र राजशब्दस्य पुरुषशब्दस्य च समासः भवति वा, अर्थात् ऋद्धस्य राजपुरुषः इति प्रयोगः भवति वा इति चेत् न भवति. So because the word ऋद्ध, the visheshana ऋद्ध is relating only to the part Rajan. It is not relating to Purusha. It is not the Purusha who is Riddha or rich. It is only the king who is rich. So a king's man is Rajapurusha. The man of a rich king ityarthe Riddha padasya राजपदस्य राजपदार्थे अन्वयः, ऋद्धपदार्थस्य राजपदार्थे अन्वयः न तु पुरुषपदार्थे. एवं सति राजपुरुषः इति वृत्तिः न भवति. किमर्थं? पदार्थस्य एकदेशे राजनि ऋद्धपदार्थस्य अन्वयः न शक्यते. Since Raja is only a part of the padartha, you cannot relate ऋद्ध to an ekadesha. अतएव ऋद्धस्य राजपुरुषः इति समासः न भवति. राज्ञः पुरुषः राजपुरुषः इति भवति, किन्तु यदि विशेषणमस्ति
तर्हि तत्र समासः न भवति। सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न इति वाक्यं। सविशेषणानां येषां विशेषणमस्ति, यथा राजन् शब्दस्य रुद्ध इति विशेषणमस्ति, तत्र वृत्तिः न भवति। वृत्तस्य च यदि वृत्तिः जाता तर्हि विशेषणयोगः विशेषणेन सम्बन्धः न भवति एकदेशस्य। संपूर्णस्य अन्वयः भवितुम् अर्हति। यु केन् से सुन्दरः राजपुरुषः, राजपुरुषपदार्थे सुन्दरपदार्थस्य अन्वयः भवति, किन्तु तत्र पदार्थस्य एकदेशे राजनि अन्वयः न भवति। समानरीत्या सीतायाः पतिः सीतापतिः इति भवति, किन्तु सुन्दर्याः सीतायाः पतिः इति यदि अस्ति तर्हि सुन्दर्याः सीतापतिः इति प्रयोगः न भवति, ततः अर्थबोधः न भवति इत्येव। द वर्ड I mean सुन्दर्याः सीतापतिः विल नॉट कन्वे द मीनिंग। अर्थबोधने सामर्थ्यं नास्ति, अत एव सामर्थ्याभावात् समासो न भवति इत्येव उच्यते। कुतः सामर्थ्यं नास्ति? एकदेशान्वयः। द विशेषण सुन्दरी is relating to an ekadesha Sita. It is not relating to the entire thing. अतएव सुंदर सीतापतिः इति भवति, because the word sundara can relate to the entire padartha. It cannot relate to only a part of a padartha. Okay. एवं एकदेशान्वयः वृत्तौ नाङ्गीक्रियते। एवं सति एकदेश पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायः। सो एकस्य पदस्य अर्थः अपरस्य पदस्य अर्थेन अन्वयं प्राप्तुम् अर्हति। पदार्थ एकदेशेन, you cannot relate it to only a particular part of a padartha, because the padartha is whole and indivisible. एवं सति भावना पदार्थैकदेशः। यदा ग्रामं गतः इत्युच्यते तत्र गतः इति कृद्वृत्तिः, तेन किम् उच्यते? गमनकर्ता उच्यते। उत्तरदेश संयोगानुकूल व्यापारवान् इत्युच्यते। तत्र स एव पदार्थः। तत्र एकदेशे गमने अथवा व्यापारे कथम् अन्वयः भवति? एकदेशान्वयः न युज्यते इति वादः। न च वृत्तिमात्रे समुदायशक्तेः वक्ष्यमाणत्वात् तत्र अन्तर्गता भावना पदार्थैकदेशः इति कथं तत्र अन्वयः इति वाच्यम् इति न वाच्यम् इत्यर्थः। किमर्थं? नित्यसापेक्षेषु एकदेशे अपि देवदत्तस्य गुरुकुलं चैत्रस्य नप्ता इत्यादाविव अन्वय अभ्युपगमात्. So there is an exception to this ekadeshanvaya niyama, which is called nitya sapeksha. Okay, so we will see that guroho kulam gurukulam iti samasah. So the abode of a guru or the clan of a guru, gurukulam, guroho kulam gurukulam. Atra devadattasya guroho kulam iti. This is very similar to the previous case, right? Ruddhasya rajyah purushah evam devadattasya guruhu. Devadattasya guroho kulam iti chet devadattasya gurukulam iti bhavati. So ruddhasya rajapurushah iti na bhavati, kintu devadattasya gurukulam iti bhavati. So we do have the prayoga saying devadattasya gurukulam. Kimartham? The word guru is a sambandhi shabda. So there is a karika of Bhartrihari. Sambandhi shabdaha sapekshaha nityam sarvas samasyate. The sambandhi shabda always requires a whose. So the minute you say guru, whose guru, kasya guruhu iti sambandhinaha apeksha asti. Okay. So it is a sambandhi shabda, sapeksha always. So in that case, in such words, okay, you can have that sambandhi shabda having the word which indicates sambandha. Tatha sati api vrittihi bhavati. Yatha devadattasya gurukulam. Evameva you say tasyaha matragraham. Say sitayaha matragraham. Sitayaha matuhu graham ityarthe tadrishaha prayogaha bhavitum arhati. Evameva chaitrasya napta. Napta namakaha janyasya janyaha. नाम पुत्रस्य पुत्र्याः वा पुत्रः
नप्ता इत्युच्यते. नप्ता is grandson, so the son of a son. So जन्यस्य जन्यः नप्ता. चैत्रस्य जन्यस्य जन्यः इत्यस्ति. चैत्रस्य नप्ता इत्युक्ते कः अर्थः? चैत्रस्य जन्यस्य जन्यः. चैत्रस्य यः जन्यः नाम पुत्रः पुत्री वा तस्य जन्यः इति. इदानीं चैत्रपदार्थस्य कुत्र अन्वयः? जन्यस्य जन्यः इत्यस्ति. प्रथमे जन्ये एव अन्वयः, न तु तज्जन्ये. Right? So the word Chaitra is not related to the whole padartha. It is only related to the first part. So the son of Chaitra. So Chaitra is related to the first son, and then you have another relation. So atrapi padartha ekadeshe अन्वयः. चैत्र पदार्थस्य कुत्र अन्वयः? एकदेशे अन्वयः. एवं देवदत्त पदार्थस्य गुरौ अन्वयः, न तु गुरुकुले. So it is not Devadattasya Gurukulam does not mean Devadatta is the Guru and it is his Gurukula. It means it is the place of the Guru of Devadatta. Devadattasya Gurau eva अन्वयः न तु सम्पूर्णे पदार्थे. एवं नित्यसापेक्षेषु अपेक्षा अस्य अस्ति इति सापेक्षः. नित्यसापेक्षः, those words which compulsorily are with an apeksha of a sambandha, which compulsorily require a related word, tatra ekadeshepi अन्वयः भवति. एवमेव यत्र भावना अस्ति अथवा कारकाणि सन्ति, कारकाणि नित्यसापेक्षानि. They always require, compulsorily require a kriya. अतः तद्विषये एकदेशे अपि अन्वयः भवति. एवं भोक्तुं पाकः भुक्त्वा पाकः इत्यत्रापि द्रष्टव्यम्. तत्र किमस्ति? इदमेव वाक्यपदीयस्य कारिका. सम्बन्धि शब्दस्सापेक्षः नित्यं सर्वस्समस्यते, वाक्यवत्सा व्यपेक्षा हि वृत्तावपि न हीयते. सापेक्षः सम्बन्धि शब्दः. So a word, a relative word which indicates a sambandhi, which is always compulsorily with an apeksha for the sambandhi. So sarvaha samasyate, we do have a samasa. Vakyavat sa vyapeksha. Vyapeksha is paraspara अन्वयः. Vakyavat yatha vakye tatha vrittau api na hiyate. So the अन्वय is not lost even when it becomes part of a vritti. In the case of, say, riddhasya rajñah purushah, if you make it riddhasya rajapurushah, अन्वयहानिः भवति. You cannot relate it. But Devadattasya Gurukulam ityatra tu अन्वयः भवति. So it is what we call the Shabda Shakti. It is the inherent capacity of the word to convey that particular meaning. So Devadattasya Gurukulam is understandable. It conveys the meaning Devadattasya Gurohu Kulam. But Riddhasya Raja Purushah does not convey the meaning Riddhasya Rajñah Purushah. Atayeva, that is what he says, Gamakatva Bhavat na Samasaha ityadi Mahabhashya uchyate. एवं भोक्तुं पाकः भुक्त्वा पाकः इत्यस्ति. भोक्तुं पाकः इत्यत्र तुमुन् प्रत्ययः. कस्मिन् अर्थे? तुमुन् नूलौ क्रियायां क्रियार्थायां. क्रियार्थायां क्रियां. When one kriya is meant for the purpose of another kriya. So that kriya which is meant for with another kriya as the uddeshya gets tumun. Yatha bhoktum pakah. Atra paka kriyartha kshamyatam bhojana kriyartha paka kriya. So paka kriya is meant for the bhojana kriya. Bhavishyat bhojanodeshyakam bhojana kartrukartrukam pachanam. So samana kartrukatvam api asti. So when the same person cooks for eating. So bhavishyat bhojana uddeshyakam. Bhavishyat kale yad bhojanam tad uddishya bhojana kartrukam pachanam. Yaha bhunkte sayeva pachati. Okay, samana kartrukatvam api tumun pratyaye uchyate. Pathitum gacchati ityukte yaha pathati sayeva gacchati. Mama putri pathatu iti uddeshyena aham gantum na shaknomi. Maya na gamyate kila. Yadi putri pathati tarhi taya eva gantavyam. Ataha samana kartrukatvam api asti. Evam
तुमुन्नर्थव्यापारः अत्र तुमुन् प्रत्ययस्य कः अर्थः भोजनव्यापारः अर्थः कुत्र अन्वेति पच धात्वर्थभावनायाम् अन्वेति अतः तत्क्रियायाः पदार्थैकदेशक्रियायामेव अन्वयः कः सम्बन्धः स्वसमानकर्तृकत्वे सति स्व अव्यवहितपूर्वत्वसम्बन्धेन भोजनक्रिया पाकक्रिययोः समानकर्तृकत्वमस्ति पाकक्रिया भोजनक्रियायाः अव्यवहितपूर्वा so before eating the cooking is happening so अत्र एकदेशे एव अन्वयः प्रसिद्धः यथा भोक्तुं पाकः एवं भुक्त्वा पाकः समानकर्तृकयोः पूर्वकाले इत्यनेन क्त्वा प्रत्ययः विहितः क्त्वार्थभावनायाः क्त्वा प्रत्ययस्यापि भोजनरूपव्यापारः एव अर्थः एकदेशे पचधात्वर्थभावनायाम् अन्वयः so the anvaya here is also with the bhavana which is ekadesha so atrapi swasamanakartakatve sati swa avyavahita uttaratvam sambandhah so bhojana kriya nantaram pakakriya ityarthah एवं सर्वत्रापि धात्वर्थभावनायाः एकदेशत्वेपि अन्वयः भवत्येव because this bhavana is sapeksha it always expects the अन्वय of kriya or I mean अन्वय of karakas so sarvatrapi अन्वयः भवति इति नवदशी कारिका so सर्वत्र भावनायाम् अन्वयः सा भावना पदार्थैकदेशः तथापि अन्वयः भवति इति प्रतिपादितम् अग्रे तत्र कश्चित् प्रश्नः उत्थाप्यते अतिप्रसङ्गम् आशङ्क्य समाधत्ते अत्र कश्चित् अतिप्रसङ्गः आशङ्क्यते किमिति कृत्वोर्थाः क्त्वा तुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित् अतिप्रसङ्गः नोद्भाव्यः अभिधानस्य समाश्रयात् इति कृत्वोर्थाः पूर्वमपि दृष्टाः कृत्वसुच् सुच् धा संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् द्वित्रिचतुर्भ्यः सुच् बहोर्धा अविप्रकृष्टकाले इत्येवं त्रयः प्रत्ययाः विधीयन्ते क्रियायाः पौनःपुन्यम् इत्यर्थे कृत्वोर्थाः क्त्वा तुमुन्वत्स्युः यथा क्त्वा प्रत्ययस्य तुमुन् प्रत्ययस्य च पदार्थैकदेशे नाम पाकः इत्यत्र भावना धात्वर्थभावना अप्रधाना तथापि तत्र अन्वयः भवति एवं कृत्वोर्थानामपि भवेत् इति प्रश्नः किमुदाहरणं कृत्वोर्थानां पञ्चकृत्वः भुङ्क्ते द्विः अधीहिते इत्यादि उदाहरणानि तत्र भोजनक्रिया पञ्चवारं अभ्यावर्त्यते एवं अध्ययनक्रिया द्विवारम् अभ्यावर्तते इत्यर्थे प्रयोगः अत्र भावना प्रधाना तत्र अन्वयः भवति एवमेव पञ्चकृत्वः भोजनं द्विः अध्ययनम् इत्यादावपि स्यात् इति आशङ्का पञ्चकृत्वः भोजनम् अत्र धात्वर्थक्रियायाः अप्राधान्यम् अध्ययनम् इत्यत्रापि अप्राधान्यं बिकास् दीस् आर् आल् भावल्युडन्तस् तत्र प्रत्ययार्थस्य सिद्धरूपस्य भावस्यैव प्राधान्यं साध्यरूपक्रियायाः अप्राधान्यम् कृत्वोर्थानां साध्यक्रियायामेव अन्वयः भवति इत्युक्तं तर्हि अत्रापि स्यात् इति आशङ्का कृत्वोर्थाः क्त्वा तुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित् भवत्येव अर्थात् एतादृशाः प्रयोगाः अपि भवन्ति इत्येव उत्तरम् तदेव वदति भोक्तुं पाकः भुक्त्वा पाकः इत्यादौ तुमुन्नुलौ क्रियायां क्रियार्थायां समानकर्तृकयोः पूर्वकाले इति क्रियावाचक उपपदे क्रिययोः पूर्वोत्तरकाले विधीयमाना अपि तुमुन्नादयः अत्र तुमुन् प्रत्ययः त्वा प्रत्ययश्च क्रियावाचक उपपदे पूर्वोत्तरकाले विधीयन्ते ते च गुणभूतां ताम् आदाय यथा जायन्ते यत्र पाकः इत्यत्र क्रिया गुणभूता तथापि तुमुन् प्रत्ययः त्वा प्रत्ययश्च भवति तथा कृत्वोर्थाः अपि स्युः एकः पाकः इत्यत्र एकस्य सकृच् इत्यनेन सकृदादेशः एकः पाकः इति प्रयोगः अस्ति
तत्र सकृत्पाकः इति प्रयोगः स्यात्। द्वौ पाकौ त्रयः पाकाः चत्वारः पाकाः इत्यत्र द्वित्रिचतुर्भ्यः सुच् इत्यनेन सुच् प्रत्यये द्विः पाकः त्रिः पाकः चतुः पाकः इति स्यात्। पञ्च इत्यत्र कृत्वसुच् स्यात् इति आपत्तिः। तथा च सकृत्पाकः द्विस्त्रिश्चतुः पाकाः इत्याद्यापत्तिः इति चेत् इष्टापत्तिः. So he says yes, this will happen. So the apatti is done assuming that such prayogas are not there, because we hear ekah pakah and dvau pakau and not sakrit pakah dvih pakah, kintu tadapi bhavati dvirvachanam ityadi darshanat. Sutra prayogah eva asti dvirvachane achi ityuchyate. Dvirvachanam dvihi vachanam dvivaram uchyate iti dvirvachanam. Atrapi vachanam iti bhavalyudante साध्यक्रिया अप्रधाना, तथापि तत्र सुच् प्रत्ययः कृतः, अतः तत्रापि भवति, यत्र प्रयोगः अस्ति तत्र भवति। अतिप्रसङ्गस्तु अनभिधानात् न इत्याह अतिप्रसङ्गो नोद्भाव्यः अभिधानस्य समाश्रयात्। अर्थात् कदाचित्तु अनभिधाने संख्यायाः एव प्रयोगः, एकः पाकः इति प्रयोगः अपि भवति, सकृत् पाकः इत्यस्य प्रयोगः न भवति। किमर्थं तथा इति चेत् अभिधानम्. सो अभिधान इज समथिंग वी टेक ऑफन इन व्याकरण. अभिधानम् नाम शिष्टप्रयोगः इत्यर्थः। यत्र प्रयोगः अस्ति तत्र भवति, यत्र प्रयोगः नास्ति तत्र न भवति। उदाहरणं प्रदर्शयति। न हि वचिरन्तिपरः प्रयुज्यते इत्यादि अभियुक्तोक्तरीत्या समाधेयम्। इदं वार्तिकमस्ति। न हि वचिः अन्तिपरः प्रयुज्यते। वक्ति वच धातुः, वक्ति वक्तः इत्यादि रूपाणि। सो गोयिंग बाय थियरी वचन्ति इति रूपं स्यात् वदन्ति इत्यर्थे। यथा वदति वदतः वदन्ति, एवं वक्ति वक्तः वचन्ति इति स्यात्। वच धातुः रूपं निष्पाद्यते, किन्तु प्रयोगः नास्ति। देयर इज नोवेयर वेयर वचन्ति इज यूज्ड। अतः किं कुर्वन्ति? न हि वचिः अन्तिपरः प्रयुज्यते इति निर्णयः एव। वच धातोः अन्तिपरः प्रयोगः नास्त्येव इत्येव निर्णयः। किमर्थं नास्ति इति चेत् अनभिधानाद् इत्येव उत्तरं। देयर इज नो अदर पॉसिबल आंसर अदर देन सेइंग इट हैज नॉट बीन यूज्ड। We do not know why. प्रयोगः नास्ति इत्यतः वचन्ति इति प्रयोगः न क्रियते इत्येव सिद्धान्तः। So this thing is called अभिधानं नाम शिष्टप्रयोगः। So शिष्टप्रयोगसत्त्वे भवति, अर्थात् सकृत् द्विः इत्यादीनां प्रयोगः भवति। शिष्टप्रयोगः नास्ति चेत् न भवति। एकः पाकः द्वौ पाकौ इत्यादि भवति इति उच्यते। कश्चित् प्रश्नः, instead of dvirvachanam, can't it be said dve vachane? If you say dve vachane, it should be dvi vachanam, because the pratipadika is dvi. Okay, you cannot have dvir. The repha there is only when you have the such, the sakara of such, which gets rutva, you have dvirvachana. Okay, so that indicates that the such is there. Without such it would be dvivachanam. Dvevachane is dvivachanam, you can have it. द्विर्वचनम् इत्यत्र रेफेण सुच् प्रत्ययः ज्ञायते, अस्ति इति ज्ञायते। सो अतः अतः किमुच्यते? कृत्वोर्थाः क्त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित्, प्रयोगाः सन्ति चेत् भवत्येव। अर्थात् गौणक्रियायाम् अपि कृत्वोर्थानाम् अन्वयः भवति यत्र प्रयोगः अस्ति। सर्वत्र एतादृश प्रयोगः नास्ति, यत्र प्रयोगः अस्ति तत्र भवति इत्येव सिद्धान्तः। केचित्तु अत्र केचन किं वदन्ति? संख्यायाः क्रियाभ्यावृत्तिगणने इत्यत्र क्रियाग्रहणं व्यर्थम्, तस्याः एव अभ्यावृत्तिसम्भवेन सामर्थ्यात् तल्लाभात्। केचन अन्यत् समाधानं वदन्ति। So some people deal with this problem. The question is द्विर्वचने ची इत्यस्ति।
द्विर्वचनम् इति प्रयोगः कथं सिद्ध्यति सुच् प्रत्ययेन सिद्ध्यति सुच् प्रत्ययः कथं भवति क्रियायाः अभ्यावृत्तिगणने क्रियया अन्वये भवति अतः गौणक्रियायामपि कृत्वोर्थानां प्रयोगः अस्ति इति कौण्डभट्टेन उक्तम् केचित्तु अन्यथा समाधानं वदन्ति कथं वदन्ति संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच इति सूत्रमस्ति तत्र क्रियाग्रहणं व्यर्थम् किमर्थं व्यर्थं तस्याः एव अभ्यावृत्तिसम्भवेन अर्थात् संख्यायाः अभ्यावृत्तिगणने कृत्वसुच इत्येव उच्यताम् अभ्यावृत्तिः नाम का पुनः पुनर्जन्म कस्य भवति क्रियायाः एव भवति इट इज ओनली अ क्रिया which can be repeated द्रव्य will not have punah punah janma dravya once it is siddha it is always there so it cannot be repeated right a dravya it is two different vyaktis of the same kind of dravya but the same dravya cannot have punah punar janma it is only the kriya which can have abhyavritti atah क्रियाभ्यावृत्तिः इति न वक्तव्यम् क्रियाग्रहणं व्यर्थम् तस्याः एव अभ्यावृत्ति संभवेन सामर्थ्यात् तल्लाभात् केवलम् अभ्यावृत्तिगणने इत्युक्ते एव अन्यस्य कस्य पदार्थस्यापि अभ्यावृत्तिः न संभवति इत्यतः क्रियालाभः भवति तर्हि क्रियाग्रहणं किमर्थम् इति चेत् तथा च साध्यमात्रस्वभावक्रियालाभाय तत् इति वाच्यम् अतः क्रियाग्रहण सामर्थ्यात् साध्यमात्रस्वभावक्रिया साध्यक्रियायाः अभ्यावृत्तिगणने एव कृत्वोर्थाः भवन्ति इति वदन्ति न च पाकः इत्यादौ तादृशी इति न अतिप्रसङ्गः पाकः इत्यत्र तु सिद्धक्रिया अस्ति न तु साध्यमात्रक्रिया अतः तत्र सकृद् इत्यादि रूपाणि न भवन्ति तर्हि द्विर्वचनम् इत्यस्य कथं साधनम् इति चेत् द्विर्वचनम् इति च द्विःप्रयोगो द्विर्वचनम् इति व्युत्पत्त्या द्विर्वचने अचि इति ज्ञापकं वा आश्रित्य उपपादनीयम् भाष्यकारेण द्विः प्रयोगः द्विर्वचनम् इति उच्यते सूत्रकारेण स्वयं द्विर्वचनम् इत्युच्यते एवं तेषां निर्देशबलेन द्विर्वचनम् इति रूपं सिद्ध्यति किन्तु सामान्यतः कृत्वोर्थानां साध्यक्रियया एव अन्वयः यत्र साध्यक्रिया तत्रैव कृत्वोर्थाः भवन्ति इति केचित् वदन्ति केचित् आहुः इत्यनेन अरुचिः प्रदर्श्यते इट मीन्स कौण्डभट्ट डस् नाट् लाइक दिस सॉल्यूशन why because बहुधा प्रयोगाः दृश्यन्ते इट इज नॉट ओनली द्विर्वचनम् द्विर्बद्धं सुबद्धं भवति इति लोकोक्तिः so that which is tied twice is tied well इत्यर्थः द्विः बद्धं द्विवारं यद् बद्धं तत् सुबद्धं सम्यक् बद्धं भवति that is you do it twice you confirm it is well done इत्यर्थः इति लोकोक्तिः अस्ति आवृत्तिः असकृत् उपदेशात् इति ब्रह्मसूत्रे अस्ति असकृत् उपदेशः so उपदेशः इति भावघयन्तः it is a सिद्धक्रिया तत्र असकृत् इति सकृदादेशस्य प्रयोगः कृतोऽस्ति व्यासेन ब्रह्मसूत्रेषु तत्रैव शाङ्करभाष्ये सकृच्छ्रवणं सकृन्मननम् इत्यादिषु श्रवणं मननम् इत्यादिभिः सकृत् इत्यस्य प्रयोगः दृश्यते एवञ्च बहुधा प्रयोगाः दृश्यन्ते इत्यतः rather than saying that साध्यमात्रक्रियया एव कृत्वोर्थाः भवन्ति इति वचनापेक्षया पदार्थ एकदेशे सत्यपि भवन्ति यत्र अभिधानं यत्र प्रयोगः अस्ति तत्र कृदन्तैरपि कृत्वोर्थानां प्रयोगः भवति इत्येव वक्तव्यम् इति कौण्डभट्टस्य मतम् ओके अतः भावना यद्यपि पदार्थैकदेशः तथापि तया अन्वयः भवति ओके यथा भोक्तुं पाकः भुक्त्वा पाकः एवमेव कृत्वोर्थानामपि प्रयोगः भवति किल इति आपत्तिः प्रदर्श्यते चेत् इष्टापत्तिः भवति कृत्वोर्थानामपि एकदेशभावनया पदार्थैकदेशः यत्र भवति भावना तेन अन्वयः भवति तादृशाः प्रयोगाः अपि सन्ति इत्युक्तम् ओके अनेन 20 कारिकाः समाप्ताः so we have one more karika it's quite some stuff I was hoping to complete it today but
We will take it in the next class, okay, because it will stretch it too much if we have to do it today. So there's a question here. Does it mean that not only kriya but also siddha padartha can be repeated? No, that is what we are saying. In vachanam, the anvaya is not with the siddha kriya but with the sadhya kriya, the ekadesha. That is why the problem. I mean, if the anvaya was with siddha kriya, there would not have been a problem. Yatohi siddha kriya padartha eva. Tena anvayah kartum shakyate. Kintu tatra anvayah neshyate. Anvayastu sadhya kriya, that which is the portion. As we saw, साध्यत्वेन क्रिया तत्र धातुरूप निबंधन सिद्धभावस्तु यस्तस्याः स घञ्यादि निबंधनः प्रत्ययेन सिद्धरूपा क्रिया उच्यते धातुना साध्यभाव क्रिया साध्यावस्थामापन्ना क्रिया उच्यते अत्र तु साध्यावस्थामापन्नया क्रियया एव अन्वयः वक्तव्यः कृत्वोर्थानां यतोहि तादृश्याः एव क्रियायाः अभ्यावृत्तिः भवति. So abhyavritti is a characteristic of sadhya kriya, not of a siddha padartha. That is why the problem, when we try to relate it with the sadhya kriya, it becomes ekadeshanvaya, just like in the other cases. So we say yes, ekadeshanvaya is accepted even for these. So generally in case of all these kridantas, the karakas go only to the sadhya kriya and not to the siddha kriya. Ataha sarvatrapi ekadeshanvayah eva bhavati. So that is why we take the sambandhi shabdah sapekshah. Yes, Sadagopan Mahodaya. Why we are not taking the logic like in the case of Vadanasya Pakaha? There also sadhya portion is taken. Same logic. It is the same logic. That is what they say everywhere. They are saying the siddhanta of the Mimamsakas and the Nayayikas is that kridanta sthale kriyaya अन्वयः न भवति इत्येव तेषां सिद्धान्तः. They say there is no kriyanvaya in case of kridanta. It is the same case everywhere, because in the kridanta the bhavana is, the sadhya bhavana is ekadesha. It is embedded within the kridanta. So sarvatrapi tatra ekadeshanvayah angikartavyah iti vaiyakaranaam siddhantah. So everywhere it is the problem and everywhere it is the answer. Even though it is ekadeshanvaya, we have to accept it. Okay. Any other questions? So we will do the last karika on next class, which is on Tuesday, and then we will hopefully we will do a quick recap of the prakarana and then complete the course. Okay. So karikaha pathamah. फणिभाषित भाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणं फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमं व्यापारो भावना सैवोत्पादना सैव च क्रिया क्रियो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते किन्तु उत्पादनमेवातः कर्मवत् स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौतिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटं धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टः तस्मादस्तु यथाकरम् अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता
प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम् यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना अविग्रहागतादिस्था यतः ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत्कृतपूर्व्यादिषु स्थिता कृत्वोऽर्थाः त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात् भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं साधुत्वं तदभावेऽपि बोधो नेह निवार्यते श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। धन्यवादाः।